ओम सूर्याय नमः। श्री मयूरकवि विरचिता सूर्यशतकम्। प्रभावर्णनं जम्भारातिभकुम्भोद्भवमिव दधतः सान्द्रसिन्धूररेणुं रक्तासिक्ता इवोघैरुदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूत्यै भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुं मुकुलपुटकुटीकोटरक्रोडलीनां लक्ष्मीमाक्रष्टुकामा इव कमलवनोद्घाटनं कुर्वते ये कालाकारान्धकाराननपतितजगत्साध्वसध्वंसकल्याः कल्याणं वः क्रियासुः किसलयरुचयस्ते करा भास्करस्य गर्भेष्वम्भोरुहाणां शिखरिषु च सिताग्रेषु तुल्यं पतन्तः प्रारम्भे वासरस्यप्युपरति समये चैकरूपास्तथैव निष्पर्यायं प्रवृत्तास्त्रिभुवनभुवनप्राङ्गणे पान्तु युष्मा त्रिभुवनभवनप्राङ्गणे पान्तु युष्मान् ऊष्माणं सन्तदाध्वस्रमजमिव भृशं बिभ्रतो भ्रद्नपादाः प्रभ्रस्यत्युत्तरीयत्विषितमसि समुद्वीक्ष्य वीतावृतीन् प्राङ् जन्तुस्तन्तून्यधायानतनुवितनुते तिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सज्जः क्रमविशददशा दशाळी विशालं स्वत्सत्सम्पादयन्तोऽम्बरममलमलं मङ्गलं वोदिशन्तु न्यक्कुर्वन्नोषधीसे मुषितरुचिसुचे वौषधीः प्रोषिताभा भासद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षक्षेदव्रणासृक्सृत इव दृशदो दर्शयन् प्रातरद्रे आताम्रस्तीव्रभानोरनभिमतनुदेस्ताद्घभस्त्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणी व्रणिभिरपघनिर्घर्घराव्यग्धकोशान् दीर्घाघ्रातानघौघैः पुनरपि घटयत्यपि एक उल्लाघयन्यः घर्मांसोस्तस्य वोऽन्तद्विगुणघनघृणा निघ्ननिर्विघ्नवृत्ते दत्ताद्धास्युद्धसङ्घैः विदधतु हृणयः शीघ्रमंहो विघातं बिभ्राणावामनत्वं प्रथममथ तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तराळास्तदनु दश दिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्यदेवद्विष इव बलिनो विश्वमाश्विष्णुवानां कृच्छ्रण्युच्छाय हेलोपहसित हरयो हारिदस्व हरन्तु उद्गाढेनारुणिं न विदधति बहुलं येरुणस्यारुणत्वं मूर्धोद्धूते कलीनक्षतरुधिररुचो ये रथाश्वाननेषु उद्गाढेनारुणिं न विदधति बहुलं येरुणस्यारुणत्वं मूर्धोद्धूते कलीनक्षतरुधिररुचो ये रथाश्वाननेषु
शैलानां शेखरत्वं सितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्खन्तः केकरांसो खचितदिनमुखास्ते मयूखाः सुखं वः दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्णे विप्रकीर्णा दिशि दिशि विरवच्चह्निसंहारभाजः दीप्तांसोर्दीर्घदुःखः प्रभवभवभयोदन्वदुत्तरनावो गावो वः पावनानां परमपरिमितां प्रीतिमुत्पादयन्तु बन्धध्वं सैकहेतुं शिरसि नतिरसा बद्धसञ्जाञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलां भोजषण्डांसयेव ते युष्माकं स्वचित्तप्रथितपृथुतरप्रार्थनाकल्पवृक्षाः कल्पन्तां निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्यां धारारायोधनायापदि सपदि करालम्बभूताः प्रपाते तत्त्वालोकैकदीपास्त्रिदिवपतिपुरप्रस्थितौ वीज्य एव निर्वाणोद्योगी योगी प्रगमनिजतनुद्वारिवेत्रायमाणास्त्रायन्तां तीव्रभानोर्दिवसमुखसुखारश्मयः कल्मषाध्वः प्राचीप्रागाचरन्त्यो अनतिचिरमचले चारुचूडामणित्वं मुञ्चन्त्यो रोचनाम्बुप्रचुरमिव दिशामुच्चकैर्चर्चनाय चाटोत्कैश्चक्रनाम्नां चितुरमविलचैर्लोचनैरच्यमानाश्चेष्टन्तां चिन्तितानाम् उचितमचरमाश्चण्डरोचीरुचो वः एकं ज्योतिर्जुसौ द्वे त्रिजगति गदितान्यब्जजास्यै चतुर्भिः भूतानां पञ्चमं यान्यलमृतुषु तथा षट्सु नानाविधानि युष्माकं तानि सप्तत्रिदशमुनिनुतान्यष्टदिग्भाञ्जिभानोर्यान्ति प्राह्णेन वत्तं दश ददतु शिवं दीधितीनां शतानि आवृत्तिभ्रान्तविश्वाश्रममिव दधतः शोषिणः स्वक्ष्मणेव ग्रीष्मेदामाग्नितप्ता इव रसमसकृद्ये धरित्र्याधयन्ति ते प्राविश्यत्तपानातिशयरुज इवोध्वान्ततोया हिमर्तौ मार्ताण्डस्याप्रचण्डाश्चिरमशुभभिदे भिषवो वो भवन्तु तन्वानाद्विग्वधूनां समधिकमधुरालोकरम्यामवस्थाम् आरूढप्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम्भोजनेत्रद्युतिनिदिनमुखे उद्भिद्यमानास्म्यश्रुश्रेणीव भासां दिशतु दशशती शर्मकर्म त्रिशो वः मौळीन्दोर्मैषमोषी द्युतिमिति वृषभाङ्केन यस्यङ्किनीव प्रत्यग्रोद्घाटिताम्भोरुहकुहरगुहासु स्थितेनेव कृष्णेन ध्वान्तकृष्ण स्वतनुपरिभवत्रस्नुनेव स्तुतोलं त्राणायस्तत्तनीयानपि तिमिररिपोसत्विषामुद्गमो वः विस्तीर्णं व्योमदीर्घा सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धि कुर्वद्भिद्भृश्य नानानगनगरनगा भोगपृथ्वीं च पृथ्वीं पद्मन्युच्छ्यास्य ते यैरुषसि जगदपि ध्वंसयित्वा तमिस्रा मुस्राविस्रावयन्द्रुद्धृतमनभिमतं ते सहस्रत्विषो नः
अस्तव्यस्तत्त्वशून्यो निजरुचिरनिशानस्वरः कर्तुमीशो विश्वं वेस्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्यां यातस्यातक्रतव्यां दिशि दिशतु शिवं सोऽर्चिषो यच्चिषामुद्गमो वः मागान्म्लाणिं मृणाली मृदुरिति दयये वा प्रविष्टो हि लोकम् लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्धमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटनभयपरित्यक्तदैर्घ्योजुषीम्नि स्वेच्छापस्यावकाशावधिरवतु सवस्तापनो रोचिरोघः अस्यामः काल एको न भवति भुवनान्तोऽपि वीते अन्धकारे सज्जः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपतेर्धाम कामाधिकं वः यत्कान्तिं पङ्कजानां न हरति कुरुते प्रच्युदाधिक्यरम्यां नो धत्ते तारकाभां तिरयति नितरामासु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्या चक्षुः सामान्यचक्षुर्विसदृशमघविद्भासत् स्वतस्तान्महो वः क्ष्मां क्षेपीयः क्षपाम्भः शिशिरतरतलस्पर्शतर्षादृतेव द्विरदकरसरः पुष्कराणीव बोधं प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि कृपये वातिवेगाद्दवीयत्स्युद्दामं ज्योतमाना दहतु दिनपते दुर्निमित्तं ज्युतिर्वः नो कल्पापायवायोरदयदयदळक्ष्माधरस्यापि गम्या गाढोद्गीर्णोज्ज्वलश्रीरहनि नरहिता नो तमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गान्न पुनः उपगतामोषमुष्णत्विषो वर्तिः सैवान्यरूपा सुखयतु निखिलद्विपदी पश्य दीप्तिः निःशेषा सेवपूरप्रवरगुरुगुणश्लाघनीयं स्वरूपा पर्याप्तं नोदयादौ दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तं यानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुं भ्रद्रस्निग्धा रुचिरिवरुचिरस्याप्तये वस्तुनोऽस्तु बिभ्राणः सुक्तिनोऽसु प्रशमितबलवत्तारकौर्जित्य गुर्वीं कुर्वाणो लीलयाधः सिहिनमपि लसच्चन्द्र कान्तावभासम् आदद्यात् अन्धकारे रतिमतिशयिनीमावहन् वीक्षणानां बालो लक्ष्मीमपाराम् अपर इव गुहो अहर्पते रातपोवहाम् ज्योत्स्नां साकर्षपाण्डुज्युतितिमिरमशी शेषकल्माषमीषजृम्भोऽम्भूतेन पिङ्गं सरसिजरजसा सञ्झया सोणसोचि प्रातः प्रारम्भकाले सकलमिव जगच्चित्रमुन्मीलयन्ती कान्तिक्ष्णत्रिसोक्ष्णां मुवनयता तूलिके वातुलां वः आयान्ति किं सुमेरो सरणिररुणिता रागैः परागैराहोऽस्यस्य महारजन
विरचिता वैजयन्ती रथस्यामाञ्जिष्ठी पृष्ठवाहा वह्लिविधुतशिरश्चामराळीनुलोकैर् आशङ्क्यालोकितैवं सवितुरघनुदे स्तात्प्रभातप्रभावः ध्वान्तध्वंसं विधत्ते न तपतिरुचिमन्नातिरूपं व्यनक्ति न्यक्त्वं नीत्वापि नक्तं न वितरति तरान्ता वदह्नस्विषं यः चप्रातर्मा विरंसि दशकलपटिमा पूरयन्मुष्मदासामासाकाशावकाशावतरणतरुणप्रक्रमोऽर्कप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणुप्रत्यक्षं यत्परोक्षं यदिह यदपरं नश्वरं शाश्वतं च यत्सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिःसद्विप्रकारं सवितुरवतु वो बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभवति नियतोद्देशलब्धावकाशं वह्नेर्दार्वादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दो यत्तुत्रैलोक्यभूषा विधिरगदहनं ह्लादिवृष्ट्यासु तद्वो बाहुल्योत्पाद्य कार्याधिकतरमवतादेकमेवार्कतेजः मेलश्चक्षुर्विजिह्मः श्रुतिजडरसनं निघ्नितघ्राणवृत्ति स्वव्यापाराक्षमत्वपरिमुषितमनः स्नानमात्रावशेषं विस्रस्ताङ्गं पतित्वा सपदपहरतादश्रियं वोर्कजन्मा कालव्यालावलीढं जगदगदयोत्थापया प्राक्प्रतापः निःशेषम् नैशमम्भः प्रसभमदमपनुदस्नश्रुलेशानुकारिस्तोकस्तोकापनीतारुणरुचिरचिरादस्तदोषानुषङ्गः दाता दृष्टिं प्रसन्नां त्रिभुवननयनस्यासु युष्मद्विरुद्धं वद्याद्भ्रध्नस्य सिद्धाञ्जनविधिरपरः प्राक्तनोर्चिप्रचारः भूत्वा झम्भस्य भेतुः ककुभिपरिभवारम्भभू शुभ्रभानो छिभ्राणाभभृभावं प्रसवमभिनवाम्भोजजृम्भा प्रगल्भा बिभ्राणाभभृभावं प्रसवमभिनवाम्भोजजृम्भा प्रगल्भा भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरीया विभ्रान्तिभ्राजमाना विभवोद्भूतये सा विभावः संसक्तं सिक्तमूलादभिनवभुवनोज्जानकौतूहलिन्या यामिन्या कन्ययेवामृतकरकलशावर्जितेनामृतेन अर्कालोकः क्रियाद्वो मुदमुदयशिरश्चक्रवाळालवालाद् उज्जद्बालप्रवाळप्रतिमरुचिरः पादप्राक्प्ररोहः भिन्नं सारुणस्य क्वचिदभिनवया विद्रुमाणां त्रिषेवा तङ्गन्नक्षत्ररत्नद्युतिनिकरकराळान्तराळं क्वचिच्छ नान्तर्निःशेषकृष्ण श्रियमुदधिमिव नान्तर्निःशेषकृष्णश्रियमुदधिमिव ध्वान्तराशिं पिर्बस्ता दौर्वः पूर्वोऽप्यपूर्वो अग्निरिव भवदघ पृष्ठयोर्कावभासः गन्धर्वै गज्जवज्ज व्यतिकरित वचो हुद्यमातोज्जवाज्यै राज्यैर्यो नारदाज्यै मुनिभिरभिनुतो वेदवेज्यैर्विभिज्य
आसाद्यापद्यतेयं पुनरपि च जगद्यौवनं सद्य उद्यन्नुद्योतो ज्योतितज्जोज्यतु दिवसकृतो साववद्यानिवोद्या आवानैश्चन्द्रकान्तैश्च्युततिमिरतया तानवात्तारकाणाम् एणाङ्कालोकपादु उपहत तमसा मोषधीनां लयेन आरादुत्प्रेक्ष्यमाणा क्षणमुदयतटान्तर्हितस्य हिमांसो राभाप्राभातिकीवो अवतु न तु नितरां तावदाविर्भवन्ति सानौ दयेन अरुणितदळपुनर्यौवनानां वनानामालीमालीढपूर्वा परिहृतकुहरोपान्तनिम्नातनिम्ना भावोपशान्तिं दिशतु दिनपतेर्भासमाना समाना राजीवरेणो समसमयमुदेति वयस्या उज्जृम्भाम्भोरुहाणां प्रभवति वयसां या श्रियै नोष्णतायै पुष्णाच्चालोकमात्रं न तु दिशति दृश्यमाना विघातं पूर्वाद्रेरेव पूर्वं दिवमनुच पुनः पावनी दिग्मुखानाम् एनां शैनी विभासा नुदतु नुतिपदैकास्पदं प्राक्तनीवः वाचां वाचस्पतेरप्यचलभिदुचिताचार्यकाणां प्रपञ्चैर्वैरिञ्चानां तथोच्चारित रुचिमदृचां चाननानां चतुर्णां वैरिञ्चानां तदोच्चारितरुचमदृचां चाननानां चतुर्णाम् उच्चेतार्चासु वाच्यच्युतिशुचिचरितं यस्य नोच्चैर्विविच्य प्राच्यं चिरमुपचिनुत्तात्तस्य चण्डार्चिषो वः मोज्झध्रेऽर्थात् धातुरागस्तरुषु किसलयो विद्रुमौघः समुद्रे दिग्मातं गोत्तमाङ्गेष्वभिनवनिहितः सान्द्रसिन्दूररेणुः सिंनिव्योमश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः सोऽनिम्नासौ खरांसो रुषसि दिशतु वा शर्मशोभैकदेशः अस्ताद्रीसोत्तमाङ्गे श्रितशशिनितमः कालकूटे निपीते याते व्यक्तिं पुरस्तात् दरुणकिसलये प्रत्युषः पारिजाते बुध्यन्त्या रक्तपीताम्बरविशद तरो दीक्षिता तीक्ष्णभानो लक्ष्मीरिवास्तु स्फुटकमलपुटोपाश्रया श्रेयसेवः नोदन्वाज्जन्मभूमिर्न तदुतरभुवो बान्धवाः कौस्तुभाज्याः पाणोपद्मं न यस्या न च नरकरिपोरस्थली वासवे स्म तेजोरूपा परैव त्रिषु भुवनतलेष्वादधाना व्यवस्थां सा श्रीश्रेयांसि दिश्याद शिशिरमहसो मण्डलाग्रोद्गतावः प्रभावर्णनं सम्पन्नं श्रीसूर्याय नमः।